व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विचारः चलति। अद्य भ्रश्जो रोपधयोरमन्यतरस्याम् अतो लोपः इति द्वयोः सूत्रयोः व्याख्यानं जायमानं विद्यते। तत्र तावत् भ्रश्जो रोपधयोरमन्यतरस्याम् इति सूत्रविषये अत्र काशिकाकारः विचारयति। स च कथयति भ्रश्जो रेफस्य उपधायाश्च रमागमः स्यात् अन्यतरस्याम्, अर्थात रमागमः अन्यतरस्यां भवति, विकल्पेन भवति इत्यर्थः। रोपधयोः इत्यत्र स्थानषष्ठी निर्देशात् उपधा रेफश्च निवर्तते, अर्थात अत्र रोपधयोः इति स्थानषष्ठी अत्र वर्तते, अतः पृथक्तया अत्र उपधा रेफश्च अत्र निवर्तते। भित्वात् चयम् अचोन्त्यात् परः भवति, मित्वात् अयम् अन्त्यात् अचः परः भवति। यथा अत्र प्रयोगः वर्तते भ्रष्टा भर्ष्टा नारायण। अत्र उक्तमस्ति भ्रश्चः रेफस्य उपधायाश्च रमिति आगमः भवति। किं तात्पर्यम् अत्र जायते? अत्र भ्रश्च इत्यत्र रेफः वर्तते भ्र इति, उपधा भवति सकारः, अतः उभयोः स्थानयोः अत्र रम इति भवति। अतः अयम् आगमः इति वक्तुं शक्यते, किन्तु अत्र किम् एतस्य विषये उल्लेखनीयम् अस्ति इति तावत् वयं विचारयामः। तत्र तावत् एतद् विषये अत्र प्रयोगः यः वर्तते तत्र प्रयोगदृष्ट्या तत्र विचारः करणीयः। अत्र भाष्यकारः अत्र अयं काशिकाकारः कथयति रोपधयोः इति स्थानषष्ठी यत्र वर्तते, स्थानञ्च प्रसङ्गः, तेन रोपधयोः प्रसङ्गे रम इति उच्यते। रोपधे न प्रयुज्येते इत्यर्थः। प्रयुज्यमानश्च रम मित्वात् अन्त्यात् अचः परः भवति, किन्तु रेफ सकारेः स्थाने भवति इत्यर्थः। विकल्पेन भवति, यथा उक्तमेव वर्तते। यथा अत्र भ्रश्ज धातुः वर्तते, भ्रश्ज धातोः अत्र त्रिच् प्रत्ययः, भ्रश्ज त्रिच् इति भवति। त्रिच् घटकस्य चकारस्य संज्ञायां जातायां भ्रश्ज त्रि इति जायते। अत्र अनेन सूत्रेण
भ्रश्चः भ्रश्य धातोः उपधा भवति सकारः, रेफः भवति भ्र घटकः रेफः, उभयोः स्थाने यत्र रम जायते। तेन अत्र भर्ज ता इति भवति। अनन्तरं भ्रश्च भ्रज सृज विर्जाज व्याज चशाम शः इति सूत्रेण जकारस्य स्थाने मूर्धन्य षकारादेशः भवति। तेन भर्ष त्रि भवति, ष्टुत्वे सति भर्ष्ट्रि भवति, स्वादिकारे सति भर्ष्टा भवति। यदा च एतत् कार्यं नैव जायते अर्थात् अर्मागमः न भवति, यतो हि वैकल्पिकः अयं विधिः, तर्हि अत्र भ्रश्ज इत्यत्र जकारस्य स्थाने षत्वे अत्र भ्रष्ट्रि इति जाते षत्वे सति भ्रष्ट्रा इति भवति। तो एवं अत्र जायते भ्रष्टा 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 एवं तुमुन प्रत्यय सति भ्रष्टुम भर्ष्टुम इति। एवं तब्यत प्रत्यय भर्ष्टव्यम भ्रष्टव्यम भ्रष्टव्यम। ल्युल प्रत्यय अत्र ल्युट् प्रत्यय भ्रज्जनम भर्जनम एवं अत्र भवति। भ्रज्जनम इत्यत्र सकारस्य शुत्वेन षकारे जस्त्वेन जकारे सति भ्रज्ज इति भवति। तो भ्रज्जनम इति जायते। यदा रमागमः तर्हि अत्र भर्ज इति भवति। अत्र जकारस्य द्वित्वे सति भर्जनम इति जायते। तेन रूपेण अत्र कार्यम् अत्र वर्तते। पक्षे तावत् संप्रसारणमपि भवति। तेन भ्रष्टः भ्रष्टवान् इत्यपि जायते, पूर्ववित्तसेन संप्रसारणं भवति। उपदेशे इत्येव बरि भृज्यते इत्यत्र न भवति, बरि भृज्यते। अत्र तु संप्रसारणं केवलं भवति, अत्र रमागमः न भवति इत्यर्थः। तो एवं रूपेण अत्र विचारः एतस्मिन् सूत्रे काशिका ग्रन्थे वर्तते। अस्तु, तावत् वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः एतद्विषये किं विचारयति। अत्र भाष्यकारः कथयति अयं रम रेफस्य स्थाने कस्मान्न भवति। रेफस्य स्थाने भवतु नाम यतो हि रोपधयोः इति स्थानषष्ठी। तेन रेफस्य उपधायाश्च स्थाने रम इति भवति इति कथनीयम्। उच्यते मिदचोन्त्यात् परः इत्यनेन अचाम् अन्त्यात् परः भवति। तर्हि अत्र प्रश्नः भवति, तस्य रेफस्य श्रवणं भवितव्यम्। रेफस्य तर्हि श्रवणं कस्मान्न भवति। या भ्र घटकः रेफः वर्तते तस्य श्रवणं कथं न भवति। तस्य श्रवणं तु करणीयं, यतो हि तस्य स्थाने तु नैव जातः। स तु रम रम इति अत्र अन्त्यात् अचः परः वर्तते, न तु रेफस्य स्थाने भवति। तर्हि भ्रश्ज इति भवितव्यम्। उच्यते षष्ठ्युच्चारण सामर्थ्यात् रोपधयोः इत्यत्र या षष्ठी स्थान षष्ठी वर्तते तदरीत्या रमिसति अनयोः अत्र निवृत्तिर्भवति। प्रश्नः भवति, तर्हि रम इति आगमो वा वर्तते आदेशो वा वर्तते। आगमश्चेत् रेफोपधयोः निवृत्तिः न स्यात्, मित्रवत् प्रवृत्तेः सत्त्वात्। आदेशश्चेत् तर्हि रोपधयोः स्थाने भवेत्।
तर्हि अत्र रम आगमो वा वर्तते आदेशो वा वर्तते इति विषयः विचारणीयः वर्तते। अत्र भाष्यकारः भारद्वाजस्य मतम् आदाय किञ्चित् वक्ति। सः कथयति भारद्वाजीयाः पठन्ति भ्रश्यो रोपधयोर्लोपः आगमो रम विधीयते, अर्थात अत्र कार्यद्वयं जायते, रेफदयोः लोपः रमागमश्च। तेन भ्रश्यो रोपधयोः रमन्यतरस्याम् इत्यस्य अत्र लोपः कथं स्यात्? यतो हि सूत्रे तु लोप इति कथनं नास्ति। इतः पूर्वं यानि सूत्राणि सन्ति तत्रापि लोप इत्यस्य कथनं चेत् स्यात् तर्हि कस्मिन् सूत्रे वर्तते? तत्र स्नान्न लोपः इति सूत्रे लोपः इति पदं वर्तते, तेन तस्य अनुवृत्तौ सत्याम् एवं भवितुम् अर्हति। अस्तु तावत् वयं स्वकीयं मतं न कथयित्वा अत्र शास्त्रकाराणां मतम् एव कथयामः। तत्र तावत् षष्ठ्योच्चारण सामर्थ्यात् अत्र रेफस्य श्रवणं सकारस्य श्रवणं न भवति। अत्र भ्रजोरोपदयोरमनतरस्याम् इति सूत्र विषये भारद्वाजीयाः तत्र कथयन्ति भ्रजोरोपदयोर्लोपः भवति, रमागमः भवति। अस्तु तावत् अत्र कैयटः एतद्विषये किं कथयति? कैयट ग्रन्थं वयं पश्यामः। कैयटः षष्ठ्योच्चारण सामर्थ्यात् इति प्रतीकमादाय वक्ति रोपधयो इति स्थान षष्ठ्याः तयोरत्र विषये अप्रयोगः प्रतिपाद्यते। रोपधयो प्रसंगे रम प्रयुज्यते, रोपधे न प्रयुज्येते इत्यर्थे रम प्रयुज्यमानः मित्वात् अन्त्यात् अचः परः भवति इति वाक्यार्थः सम्पद्यते। यस्य तु देशान्तरे नास्ति विधानं सस्थानि देश एव भवति तत्प्रसंगे तस्य विधानात् विशिष्ट देशश्च स्थानिनः प्रसंगे इति तद्देशेन आदेशेन भाव्यम्। अर्थात अत्र चेत अत्र स्थान षष्ठीनिर्देशेन तथा उच्यते तर्हि स्थानी देशः अने स्थान्यादेश भावत्वेन तत्र अर्थात् भ्रश्च इति प्रसंगे भर्ज इति आदेशः भवति इत्येव रूपेण अत्र कथनीयं रमागमस्य विधाने सति। एवं भारद्वाजीयाः पठन्ति इति प्रतीकमादाय अत्र कथयति ते हि सनः इक्तिच लोपः इत्यतः लोपग्रहणम् अनुवर्त्य। सनः इक्तिच लोपः इति सूत्रं वर्तते। एतत् सूत्रं तावत् सनः इक्तिच लोपः इति सूत्रं तत्र पूर्वमेव वर्तते। सनः इक्तिच लोपश्चान्यतरस्याम् इति सूत्रम्। अत्र लोपः इति पदस्य अनुवृत्तिर्भवति, तेन इत्थमपि अत्र व्यवहारः करणीयः इति कथनस्य आशयः। अग्रे तावत् तत्र प्रश्नः भवति, तत्र लोपग्रहणम् अनुवर्त रोपधयो लोपं रमागमं च अन्यतरस्यां विदधाति इति एव रूपेण प्रश्न तत्र समाधानं करोति भारद्वाजीयः। अत्र वार्तिककारः किं कथयति? स कथयति भ्रष्टादेशात् संप्रसारण विप्रतिषेधेन। भ्रष्टादेशात् संप्रसारण अर्थात भ्रष्टादेशं तत्र परत्वात् प्रवादे अत्र संप्रसारणं भविष्यति। संप्रसारणं विप्रतिषेधेन भवति। भ्रष्टस्य अवकाशः भ्रष्टा भ्रष्टुं संप्रसारणस्य कः भृज्यति। अत्र भ्रष्टः भ्रष्टवान् इत्यत्र उभयोः प्राप्तिर्भवति, परत्वात् अत्र संप्रसारणं भवति। एवं अत्र भाष्यकारः वार्तिकस्य व्याख्यानं विदधाति। प्रश्नः भवति, अत्र विप्रतिषेधः वक्तव्यो वा न वा वक्तव्यः, अथवा स्वयमेव भविष्यति, किमत्र करणीयम्?
स तर्हि पूर्वप्रसेदः वक्तव्यः। भाष्यकारः कथयति न वक्तव्यः। तर्हि कथं समाधानम् एतस्य स्यात्? अत्र वार्तिककारः कथय रसोर्वर्वचनं सिद्धं, वचनात् सिद्धं, रसोर्वर्वचनात् सिद्धं, रसोर्वा री भवति इति वक्ष्यामि। रसोः वा री भवति अर्थात अज विशिष्टस्य रेफस्य सकारस्य च स्थाने ऋकार इति आदेशो भवति। अर्थात भ्रश इत्यत्र रेफस्य सकारस्य च स्थाने रि भवति, तेन भृज इति रूपं जायते। एवं रसोर्वर्वचनात् सिद्धम अर्थात संप्रसारण कथनस्य आवश्यकता नास्ति। रसोर्वर्वचनं वचनम् इत्येव तत्र स्वरूपं स्यात्। तेन रकारस्य साचकस्य रेफस्य साचकस्य सकारस्य स्थाने अत्र रि भवति। न एवं क्षमतां, तत्र साचकस्य रेफस्य सकारस्य, अत्र साचक इति विशेषणं केवलं रेफस्य वर्तते, सकारस्य नास्ति। सकारः सामान्यरूपेण गृह्यते। उभयोः स्थाने अत्र ऋकारि शब्दो वा देशः स्यात्। वैकल्पिकः रि इति आदेशः भवति। तत्र कृते अकिङ्गिति गुणः प्रवर्तते। तत्र किञ्चित् भिन्ने प्रत्यये परे अत्र गुणः भवति, तेन भ्रष्टा इति भवति। ऋकाराभाव प्रसंगे भ्रष्टा इति भवति। किङ्गिति रि शब्दे भ्रष्टम इति भवति, अर्थात तत्र गुणः न भवति। तदभाव पक्षेपि संप्रसारणे सति भ्रष्टम इति नार्थः पूर्वप्रतिषेधेन, अर्थात अत विप्रतिषेधत्वात् अत्र संप्रसारण विधानस्य आवश्यकता एव नास्ति। प्रश्नः भवति रसोर्वर्वचने सिचि वृद्धेर्भ्रस्यादेशो वक्तव्यः। रसोर्वर्वचने रसोः रि वचने इत्यर्थः। वर्वचने नाम रि वचने वैकल्पिक रि विधाने सिचि वृद्धे भ्रस्यादेशो वक्तव्यः। सिच वृद्धे भ्रस्यादेशो वक्तव्यः। वृद्धौ कृतायाम इदमेव रूपं स्यात् अभ्राक्षीत्, इदं न स्यात् अभार्क्षीत्। तर्हि किं करणीयम्? अत्र उच्यते सर्वथा वयं पूर्वविषेधान् न मुच्यामहे, सूत्रं च भिद्यते। अर्थात सर्वथा वयं अत्र पूर्वविषेधात् न मुच्यामहे, अर्थात तस्य निषेधः सम्यक्तया अस्माभिः न क्रियते, परन्तु सूत्रभेदः भवति। किं तात्पर्यम् एतस्य भाष्यकथनस्य? तदा उच्यते भ्रश्चेः सिचि ऋभावं विकल्पितं बाधित्वा परत्वात् नित्यं हलन्तलक्षणा वृद्धिः प्राप्नोति। ऋभावार्थः पूर्वप्रतिषेधः वक्तव्य एव। एतदर्थम् अत्र ऋभावस्य सर्वथा प्रतिषेधः न भवितुमर्हति। तेन रूपद्वयम् अत्र सिद्ध्यति, भ्राक्षीत् इति अपि सिद्ध्यति, अभार्क्षीत्। अर्थात यदा वृद्धि, यदा ऋभावः तदा अभार्क्षीत्। यदा तत्र यतो हि ऋभावः वैकल्पिकः, यदा न भवति तदा वृद्धौ सत्याम् अभ्राक्षीति भवति। तो एवं अत्र प्रतिपादितं वर्तते। तर्हि अत्र किं करणीयम्? रसोर्वर्वचनम् इति वाक्यं पृथक्तया करणीयं वा, अथवा परत्वात् अत्र तत्र संप्रसारण विधानं वा करणीयं? किं करणीयम् एतद्विषये इति प्रश्नः जागर्ति। अत्र विषये वयं पूर्वं यद् व्याख्यानं जातं तद् विषये कैयट ग्रन्थम् उद्योत ग्रन्थं पश्यामः। यतो हि कैयटोपि अत्र बहु विचारितवान्, एवं नागेशभट्टोपि तथैव सम्यक्तया अत्र स्वीयं विचारं प्रास्तौत्। तत्र उच्यते अत्र इतरोत्रापि पूर्वविच्छेदः वक्तव्यः इति तुल्यतां प्रतिपादयन्नाह रसोरिति। रसोर्वर्वचने वृद्धेर्भ्रस्यादेशो वक्तव्यः
इति यद् वार्तिकस्य व्याख्यानं भगवतः भाष्यकारस्य तत्र रसोरिति प्रतीकमादाय अत्र उच्यते भ्रश्चे सिचि ऋभावं विकल्पितं बाधित्वा ऋभावं विकल्पितं तद् बाधित्वा परत्वात् नित्यं हलंत लक्षण वृद्धि प्राप्नोति इति ऋभावार्थः पूर्वविषेधो वक्तव्यः तेन रूपद्वयं सिद्ध्यति अभ्राक्षीत् अभारक्षीत् इति। अत्र एकः प्रश्नः उत्थापितः कैयटेन ननु ऋभावो नित्यः कृतायाम विरुद्धौ एकदेश विकृत न्यायात्वात् प्रसंगात् वृद्धिस्तु शब्दांतर से प्राप्तवन विधि अनित्य इति रीत्या तत्र वृद्धि न भवितुम् अर्हति। अतः ऋभावः नित्या वृद्धि अनित्या फलतः अत्र परत्वात् नित्यं बलवति इति रीत्या अत्र ऋभावः भविष्यति तदभावे अत्र वृद्धि स्यात्। अत्र अजाकृतेरेकत्वात् नास्ति वृद्धे शब्दांतरस्य प्राप्ते इति अनित्यत्वम् इति प्राप्त्या अनित्यत्वम् इति द्वयोः नित्ययोः परत्वात् वृद्धि प्रसंगः। तत्र उच्यते वृद्धि शब्दांतरस्य प्राप्ति प्रसंगात् अनित्या तदा उच्यते अजाकृतेरेकत्वात् अर्थात अजाकृतेः एकत्वात् तत्र अत्र किं स्यात् अत्र नास्ति वृद्धि शब्दांतरस्य प्राप्त्या अनित्यत्वम् अतः वृद्धि अनित्या न भवति फलतः वृद्धिरपि नित्या एवं अत्र ऋभावोऽपि नित्यः उभयोः नित्ययोः परत्वात् अत्र वृद्धि प्रसंगः। चेदुच्यते अंतरंगः ऋभावः तर्हि एतदपि न सिचि अंतरंगत्वम् अस्ति इति ज्ञापयिष्यते सिच परे यत् कार्यं तत् अंतरंगं भवति इति ज्ञापयिष्यते। रंभावे तु क्रियमाणे परत्वात् वृद्धौ कृतायां पुनः प्रसंगे विज्ञानात् रम सति सिद्धम तेन अभारक्षित इत्यपि भवति अर्थात परत्वात् तत्र तु वृद्धि भवति पुनः प्रसंग विज्ञानात् इति परिभाषया पक्षे तत्र रंभावपि भवति तेन अभारक्षित इत्यभवति एवं अभ्राक्षित इत्यपि भवति इत्येवं रूपेण अत्र प्रतिपादितम्। अत्र नागेशः अत्र किञ्चित् प्रतिपादयति स न सित्यन्तरङ्गम् इति ज्ञापयिष्यते इति प्रतीकमादाय अत्र कहते अयं निषेधः उभयोः अस्थानिकत्व एव णीश्रीग्रहणस्य सजातीयापेक्ष ज्ञापकत्वात् इति तु नाश्रितम् इको गुणवृद्धि इति सूत्रे भाष्ये उक्तत्वात् ज्ञापितम् इति वक्तुं युक्तम् अग्रे तु भाष्ये क्वापि इदं न दृश्यते इति ध्येयम् बहुस्थानिकत्वेन अस्यापि बहिरंगत्वमेव वर्तते। कस्य बहिरंगत्वं वर्तते? ऋभावस्य बहुस्थानिकत्वेन ऋभावस्यापि अत्र बहिरंगत्वं वर्तते। अतएव न सित्यन्तरंगम् इत्यस्य अभावेपि न क्षतिः इति पृथक्तया स्वीयं विचारं प्रास्तौतु नागेशः। अतएव न सित्यन्तरंगम् इत्यस्य अभावेपि न क्षति इति उत्पादितम्। अग्रे तावत् पुनः प्रश्नः भवति ननु रम भाव मतेपि अयं पूर्वप्रतिषेधः आवश्यकः अन्यथा परत्वात् वृद्धौ सकृद् न स्यात् यतो हि सकृत् गतौ यद् बाधितं तद् बाधितमेव इति रीत्या तस्प्रवृत्तिरेव न स्यात् रमभावस्य इत्युक्तम्। तदा उच्यते रमभावे तु क्रियमाणे परत्वात् वृद्धौ कृतायां पुनः प्रसंग विज्ञानात् इति रम सति सिद्धम् इति रूपेण प्रतिपादितम्। अत्र
नागेशः किञ्चित् विचारयति। स कथयति तत्र रम च अकाराद् उत्तरः इति सिद्धम्। रम अत्र अकाराद् उत्तरः भवति, किन्तु इदम् उपलक्षणं भवति। वरीभृज्यते इत्यत्र नित्यतया जद्वयश्रवणार्थं ऋभावात् संप्रसारणं पूर्व प्रतिषेधेन इत्यस्य आवश्यकत्वात् अतः अत्र द्वित्वं भवति। किंच अपित लिटि ऋभावो असंयोगात् परत्वेन कित्वे गुणाभावे बभ्रजतु इति स्यात्। अर्थात लिटि परे ऋभावे असंयोगात् परत्वेन अत्र कित्वे कित्वात् तत्र गुणाभावः न भवति, फलतः बभ्रजतु इति स्यात्। इष्यते तु बभर्जतु इति। तत्सिद्ध्यर्थं रमेव कार्यः, न च सन्निपात परिभाषा अत्र कश्चन दोषः। शब्दतः अर्थतः वा अस्य अकित् सन्निपात लक्षणत्वाभावात् सर्वं चेदम् अत्र सूत्रं च इति चेन अत्र संगृहीतम् इत्येव रूपेण अत्र नागेशोऽपि एतद्विषये प्रतिपादितम्। तो सर्वं विचार्य यद अत्र उपलभ्यते तत् एतदेव यत् अत्र पक्षे संप्रसारणं भवति परत्वात् संप्रसारणाभावे अत्र रमागमे सति अत्र एते प्रयोगाः सिद्ध्यन्ति। यत्र वृद्धि इत्यत्र वृद्धिं प्रवाद्ये अत्र रमागमः भवति, तो रमागमस्य विषये अत्र चिन्तनम्। भाष्यकारः अत्र प्रतिपादितवान् यथा न्यासमेव अस्तु, यथा उक्तं वर्तते भ्रजोरोपदेव रमन्नतरस्यां तथैव भवतु। प्रश्नः भवति ननु चोक्तं भ्रस्यादेशात् संप्रसारणं पूर्व प्रतिषेधे। भ्रजादेशात् पूर्व प्रतिषेधे पूर्व संप्रसारणं प्रवर्तते। तस्य समाधानं कथं भवेत्, यतोहि भवता तत्र दोषः दत्तः। तदा भाष्यकारः अत्र विचारयति इदं हि संप्रधार्यं भ्रजादेशः पूर्वं करणीयः अथवा संप्रसारणं करणीयः। किमत्र करणीयम्? भाष्यकारः करे परत्वात् भ्रष्टादेशः करणीयः। नित्यत्वात् संप्रसारणं करणीयम्। कृतेपि भ्रष्टादेशे प्राप्नोति अकृते प्राप्नोति। भ्रष्टादेशे कृते प्राप्नोति अकृते प्राप्नोति। कृतेपि तावत् भ्रष्टादेशे तो अत्र विचार्यते परत्वात् भ्रष्टादेश नित्यत्व संप्रसारणं कृते भ्रष्टादेशे प्राप्नोति अकृते प्राप्नोति। भ्रष्टादेशोऽपि नित्यः कृते संप्रसारणे प्राप्नोति अकृते प्राप्नोति इति विचारः जाता है। तदा प्रश्नः भवति कथं? कारणं वर्तते यो असौ ऋकारे रेफः तस्य उपधायाश्च कृतेपि प्राप्नोति। भ्रष्टादेशः अनित्यः नहि कृते संप्रसारणे प्राप्नोति। किं कारणं? नहि वर्णैकदेशः वर्णकेन गृह्यन्ते इति रीत्या तस्य ग्रहणं न स्यात्। अथापि कथञ्चित् हृद्यन्ते एवमपि अनित्यः वर्तते। कथम्? उपदेशे इति वर्तते। तच्च अवश्यम् उपदेश ग्रहणम् अनुवर्त्यम् तेन वरीभृज्यते इति तस्य सिद्ध्यर्थम्। इत्थम् अत्र विचारः एतस्मिन् सूत्रे सञ्जातः। अत्र वरीभृज्यते इति प्रतीकमादाय अत्र प्रतिपादयति कैयटः। सः कथयति यत् भ्रष्योरुपदेशे यो रेफः तस्य स्थाने रम इति भवति। अत्र ऋकारावयवः भ्रज्ये उपदेशे भ्रज्ये रेफो भवति। वरीभृज्यते इत्यत्र तन्मध्ये पतितः तद्ग्रहणेन गृहीते इति रीत्या
रीकः रेफः भ्रजेर भवति इति रम प्रसंगः इत्येव प्रतिपादितवान्। भ्रजेः उपदेशे तु न असौ रेफः इति रम भाव एव अनंत विकारे अन्त्यस्य देशस्य इति कल्पना नैव करणीया। एवं रीत्या अत्र भ्रजोपदेशे तो नासौ रेफः इति रम भावः अनंत विकारेन्त्यस्य देशस्य इति रीत्यात्र प्रयोजनाभावात् तस्य आश्रयणमेव न कृतं वर्तते। तो इत्थं कैयटोपि अत्र तथैव व्याख्यातवान्। अधुना तावत् सूत्रं वर्तते अतोलोपः। अतोलोपः हि सूत्र विषये पूर्वं काशिकाकारः किं प्रतिपादयति तद्विषये वयं वदामः, अनन्तरं भाष्यदृष्ट्या विचारं कुर्मः। अत्र भाष्यकारः कथयति अकारान्तस्य लोपः भवति आर्धधातुके परे। अतोलोपः हि सूत्रस्य अर्थात् आर्धधातुकस्य लोपः भवति आर्धधातुके परे। तो एवं अत्र विषये प्रयोगः अत्र दत्तः वर्तते। चिकीर्षिता चिकीर्षितुं चिकीर्षितव्यं धेनुतः क्वणुतः। अत्र कर्तुम् इच्छति चिकीर्षति। अत्र सन्नन्त चिकीर्ष धातोः अत्र रौन्द्रिचौत्रेण त्रिच् प्रत्ययः तुमुन् प्रत्ययः एवं तव्यत् प्रत्ययः, एते त्रयः प्रत्ययः अत्र दर्शिताः। अत्र चिकीर्ष इति सन्नन्त धातुः, सन्नन्त्या धातवः इति सूत्रेण तस्य धातु संज्ञा जायते। तत्र यदा त्रिच् प्रत्ययः तुमुन् प्रत्ययः तव्यत् प्रत्ययः चिकीर्ष त्रि चिकीर्ष तुमुन् चिकीर्ष तव्यत्। तो एवं अत्र विषय किं भवति, यदा त्रिच् प्रत्ययः इडागम तो अर्ध धातुके अत्र परे यः चिकीर्षत्र सघटकः अकारः तस्य लोपः भवति। अनेन सूत्रेण वर्ण सम्मेलने सति चिकीर्षित्री इडागमे सति एवं चिकीर्षि तुमुन् तत्र तुमुन् प्रत्यय सति चिकीर्षितव्यम् अत्र तव्यत् प्रत्यय सति। सर्वत्र एतेषाम् आर्धातुकत्वात् तत्र इडागमः भवति। आतोलोपिटि च इति सूत्रेण तत्र एतद्विषये अत्र अकारान्तस्य अर्धातुके लोपः, अर्धातुके परे अत्र त्रिच् इति भवति, तुमुन् इति भवति, तव्यत् इति भवति। तस्मिन् परे अत्र यः अकारः ह्रस्वः अकारः तस्य लोपः भवति। तेन चिकीर्षिता चिकीर्षितव्यं चिकीर्षितम्। एवं एतेषां प्रयोगाणाम् अत्र उदाहरणत्वेन प्रस्तुतिः वर्तते। एवं धेनुतः कृणुतः, अत्र धेनुतः कृणुतः अत्र धी धातोः अत्र धीवि धातु एवं क्रीवि धातु वर्तते। अत्र इति तत्वात् अत्र इतो नुम् धातु इति सूत्रेण नुमागमः। जय श्री राम। तेन धिन धिन्नवा इति भवति, कृण्वा इति भवति। अत्र यदा तनादिक्रिभ्यः उ इति सूत्रेण उ प्रत्ययः भवति तस्य आर्धातुकत्वात् अत्र धिन् व कृण्व इति वकारस्य लोपे अत्र तस्मिन् आर्धातुके उ प्रत्यये परे एवं अत्र आर्धातुके त्रिचि परे तुमुन् परे तव्यत् परे अत्र चिकीर्ष घटकः यः सकार तस्य सकार घटकः आकार तस्य लोपः भवति। इडागमः तु भवत्येव तस्मिन् परे चिकीर्षिता चिकीर्षितुं चिकीर्षितव्यम् इति रूपं जायते। धेनुतः कृणुतः इत्यत्रापि तथैव उ प्रत्ययस्य आर्धातुकत्वात् अत्र वकारस्य लोपे
अत्र धेनुतः कृणुतः इति रूपं भवति। अत इति किम्? अतः एव लोपः भवति। तर्हि तद्विधानात् चेता स्तोता इत्यत्र न भवति। तवर्करण सामर्थ्यात् तद्विषये अत्र किं करणीयम् इति प्रश्नः भवति। तो अत्रापि तत्र अर्धात् अकारान्तस्य अर्धातुके परिलोप भवति। तो अत्र यः प्रत्ययः तस्य तु लोपः न भवति, किन्तु धेनुतः कृणुतः इत्यत्रापि अर्धातुके परे अत्र न घटकः यः अकारः तस्य लोपः भवति। अत्र तेन धेनुतः कृणुतः इति जायते। अत इति किं? चेता स्तोता। अत्र अतः नास्ति, अतः अत्र एतत् उदाहरणं न स्वीक्रियते। तपर्करणं किं? याता माता। अत्र तु इत्यनेन ह्रस्वकारस्य भी ग्रहणं भवति दीर्घाकार, तेन याता माता इत्यत्र न भवति, यातावात इत्यत्र। अर्धातुके किम्? तो एवं एतत् अत्र तपर्करणात् याता वाता इत्यत्र। अर्धातुके किम्? वृक्षत्वं वृक्षता। अत्र त्वतल प्रत्ययः एतेषाम् अर्धातुक संज्ञा नास्ति, यतोहि एते सुप्रत्ययः सुपः विहिताः वर्तन्ते। एवं रीत्या अत्र विचारः समागतः। तो इत्थम् अग्रे तावत् तत्र उच्यते आर्धातु वृद्धि दीर्घाभ्याम अतो लोपः पूर्ववृत्तिषेधे। वृद्धेरपि प्राप्तिर्भवतु दीर्घस्यापि प्राप्तिर्भवतु सर्वं प्रवाद पूर्ववृत्तिषेधेन अत्र अतो लोपः भवति। तेन चिकीर्षकः इति वृद्धेः विषयः वृद्धिं प्रवाद्य प्रवर्तते। चिकीर्षका जिहीर्षतः, चिकीर्षते जिहीर्ष्यते इत्यत्र। अत्र तो एवं अत्र चिकीर्षकः जिहीर्षकः इति वृद्धि विषयकं स्वरूपं वर्तते। चिकीर्षते जिहीर्षते इति अत्र दीर्घ कार्यं वर्तते। एवं रूपेण एतस्य विषये अत्र काशिका ग्रन्थे प्रतिपादनं वर्तते। भाष्यकारः अत्र विचारयति, तद्विषयेपि ज्ञातव्यं वर्तते। ण्यल्लोपाभियं यण गुण वृद्धि दीर्घत्वेभ्यः पूर्व विप्रतिषिद्धम्। अर्थात ण्यल्लोप ण्यत् विधान, लोप विधान, इयंग विधान, यण विधान, वृद्धि विधान, गुण विधान, दीर्घ विधान, एतेभ्यः विधानेभ्यः अत्र पूर्व प्रतिषेधेन अत्र अतोलोपः इत्यनेन लोपः भवति। णिलोपस्य अवकाशः कार्यते हार्यते, अत्र णेन लोपः भवति। इयङः अवकाशः श्रियौ श्रियः इति भवति। यः उभयं प्राप्नोति आटिटत् आशिषत्, तेन अत्र प्रबाध्य अत्र तावत् पूर्वतिषेधात् अतो लोपः भवति। आटिटत् आशिषत्। ननु चात्र यणादेशेन भवितव्यम्। यणादेशः स्यात्। इदं तर्हि अततक्षत् अररक्षत् इति वर्तते। हिरण्यकाचः इति सूत्रेण अत्र यण बाधनात् भवति, किन्तु तत्र सम्प्रसारणम् अत्र करणीयमासीत् इति कृत्वा तस्य कथनमत्र वर्तते। यणादेशस्य अवकाशः निन्यतुः निन्युः णिलोपस्य स एव अत्र तत्र आटिटत् आशिषत् इति। इह उभयम् आटिटत् आशिषत् इति उभयो प्राप्नोति। अत्र अतो लोपः इति भवति। वृद्धेः अवकाशः सखायो सखायः, णिलोपस्य सः
स एव तत्र क्षमतां णिलोपस्य अवकाशः कार्यते हार्यते इति वर्तते। स एव तात्पर्यं णिलोपस्य अवकाशः स एव अर्थात् तत्र कार्यते हार्यते इत्येव। वृद्धे अवकाशः सखायो सखाया णिलोपस्य अवकाशः स एव अर्थात् कार्यते हार्यते इति वर्तते। इवं प्राप्नोति कारयते कारकः हार्यते हारकः इति। तत्र अतो लोपः इति लोपस्य प्राप्तिर्भवति। एवं गुणस्य अवकाशः चेतास्तोता अत्र गुणः भवति। णिलोपस्य अवकाशः तत्र आठिटत् आशिषति णिलोपस्य अवकाशः इह वयं प्राप्नोति कारणहारण। एवं दीर्घत्वस्य अवकाशः चीयते स्तूयते इति णिलोपस्य अवकाशः तत्र णिलोपस्य अवकाशः स एव इह वयं प्राप्नोति कार्यते हार्यते इति णिलोपः भवति अत्र विप्रतिषेधे। प्रश्नः भवति तर्हि पूर्वविपरिच्छेदः अत्र वक्तव्यो वा न वा वक्तव्यः। उच्यते सन्तु अत्र एते विधयः सन्तु एतेषु विधिषु कृतेषु अस्थानिभद्वाद णि प्रसंगेन ग्रहणात् लोपः अनन्तरं भविष्यति अतः कश्चन दोषः भवति। उच्यते नैवं शक्यम् इयङादेशे हि दोषः स्यात् किम् अन्त्यलोपः प्रसज्येत्। तर्हि किं करणीयम्? तब उच्यते अल्लोपस्य इयङो तत्र अल्लोपस्य इयं ग्रहणयोः नास्ति संप्रधारण इत्युक्ते। पुरोन्तु उच्यते नैव शक्यम् इयङादेशे हि दोषः स्यात् किम् अन्त्यलोपः प्रसज्येत्। अल्लोपस्य इयं ग्रहणयोश्च अल्लोपस्य इयं यणोश्च नास्ति संप्रधारणा कथं वृद्धे अवकाशः प्रियमाचिष्टे प्राप्यति इत्यत्र भवति। अल्लोपस्य अवकाशः चिकीर्षिता चिकीर्षितम् इत्यत्र वर्तते। चिकीर्षकः जिहीर्षकः अत्र उभयोः प्राप्तिर्भवति। गुणस्य अल्लोपस्य च नास्ति संप्रधारण अर्थात् अनयोः अत्र संप्रधारणः नास्ति। कथम् अत्र उभयोः प्राप्तिर्भवति तथा अत्र विप्रतिषेध कार्यम् अत्र न प्रवर्तते। दीर्घत्वस्य अवकाशः अपि काकः शेना इत्यत्र दीर्घः भवति। अल्लोपस्य स एव इति कथनस्य चिकीर्षिता जिहीर्षितुम् इति वर्तते। एवं ये उभयं प्राप्नोति तावत् अत्र चिकीर्षते जिहीर्षते इत्यत्र प्रश्नः भवति तर्हि पूर्वविप्रतिषेधो वक्तव्यो वा न वक्तव्यः। विचारयन्तु तत्र विप्रतिषेधे परं कार्यम् इत्यत्र पूर्वविप्रतिषेधस्य निषेधः कृतः वर्तते। कथमिति? परशब्दस्य तत्र इष्टवाचिं मत्वा परशब्दम् इष्टवाचिं मत्वा तदेव स्मारयति यत्रापि भाष्यकारः स तर्हि पूर्वविषेधो वक्तव्यः न वक्तव्यः। इष्टवाची परशब्दः विप्रतिषेधे इष्टम् अर्थात यद इष्टं तद्भवति। तत्कार्यं पूर्वमपि भवितुमर्हेत् परमपि भवितुमर्हेत्। एवं तत्र सम्यक्तया भाष्यकारः अत्र प्रतिपादितवान्। प्रज्योरोपधर्मनतरस्यामि इति सूत्रम् अथ अतो लोपः इति सूत्रम् अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारत।